समग्र भारतवर्षस्य सुप्रसिद्धं तीर्थस्थलम् इदं नीलकण्ठधाम वर्तते। एवं। तर्हि अत्र भवन्तः समागताः, तर्हि कीदृशी अनुभूतिः? मम अत्र आगमनस्य एषः द्वितीयः अवसरः वर्तते। पूर्वं दशभ्यः वर्षेभ्यः पूर्वं यदा आगतवान् हम्म, तत्समयेपि एतादृशं तीर्थस्थलं सुव्यवस्थितं तीर्थस्थलं प्रायः समग्रे भारते मया इतः पूर्वं न दृष्टं। हम्म, दशवर्षाणाम् अनन्तरं यदा पुनः आगतवान् तदानीम् इतोपि सवैभवेन इदं तीर्थस्थानम् इदानीमपि विराजते। हम्म, अत्र मया एकं वैशिष्ट्यम् एतद् स्वामिन् दृष्टं वर्तते। अ, कश्चिद् सिद्धान्तः भवति अथवा किमपि दर्शनं भवति, तस्य पक्षद्वयं भवति। हम्म, एकः सैद्धान्तिकः पक्षः भवति, एकः व्यावहारिकः पक्षः भवति। एतस्मिन् तीर्थस्थाने एतस्य सम्प्रदायस्य एतस्य सिद्धान्तस्य एतद् पक्षद्वयमपि अत्र हम्म, व्यवहारगोचरं भवति। प्रातः 5 वादनात् आरभ्य मया तत्र अभिषेकविषये पूजनविषये तत्र तत्सर्वमपि दृष्टं तत्र रात्रिपर्यन्तं। तत्र मन्दिरदर्शनं भवद्भिः कृतम्, हा, एवञ्च अभिषेकस्य दर्शनं कृतं। तद्विषये भवताम् अनुभवः कीदृशः? अत्यन्तम् अद्भुतः अनुभवः वर्तते। प्रातः ब्राह्मे मुहूर्ते एतादृश नर्मदानद्याः तटे भगवतः स्वामिनारायणस्य नर्मदाजलेन घृतेन दुग्धेन शर्करया एवं विविधद्रव्यैः यत् अभिषेककर्म भवति तद् अत्यन्तम् अद्भुतं वर्तते। अपि च एतादृशे दिव्ये स्थले वस्तुतः एतादृशं यत् कर्म तस्य कर्मणः साक्षिणः यदा वयं भवामः हम्म, सा अनुभूति वस्तुतः आन्तरिकी अनुभूति दिव्य अनुभूति भवति। सा अनुभूति मया अत्र दिनद्वये मया अत्र उपविश्य एषा अनुभूतिः सम्प्राप्ता रात्रौ अनुभूता वर्तते। रात्रौ नगरयात्रा एवम् आरतिदर्शनं जातं, हा, तत् कथम्? तत्तु वस्तुतः किम् अस्ति, भगवतः जगन्नाथस्य रथयात्रा तु वर्षे एकवारमेव भवति। हम्म, अत्र तु प्रतिदिनं रथयात्रा भवति, हम्म, नगरयात्रा भवति, रथयात्रा भवति, यत्र भक्तानाम् उपरि अनुग्रहाय भगवान् हम्म, स्वयं प्रकटस्वरूपेण बहिरागत्य भक्तानां सम्मुखं गत्वा तेषां मध्ये गत्वा दर्शनं ददाति। अतः स वैभवेन अपि च सर्वमपि अत्र यत् कर्म मया दृष्टं वर्तते प्रातः अभिषेक आरभ्य अभिषेकाद् आरभ्य रात्रौ शयन आरतिपर्यन्तं मया तत्र समग्रमपि अत्र दृष्टं वर्तते। तत् सर्वमपि वस्तुतः अस्माकं शास्त्रोक्तविधानपूर्वकं भवति। प्रातः अभिषेक कर्म यदा भवति तदानीमपि तत्र वेदमन्त्राणाम् उच्चारणपूर्वकं हम्म, शास्त्रोक्तविधानपूर्वकं भवति। मध्याह्ने सायंकाले नगर यात्रा भवति। सापि वस्तुतः अस्माकं ये सामान्यजनाः वर्तन्ते तान् जनान् वयं कथम् अध्यात्मं प्रति प्रेरयितुं शक्नुमः, हम्म, तेषां दृष्टिः कथं शास्त्रं प्रति भवेत्, अस्माकं यः सिद्धान्तः वर्तते अस्माकं यः वैदिकः सिद्धान्तः वर्तते तं वैदिकं सिद्धान्तं प्रति तेषां दृष्टिः कथं भवेत् तदर्थम् इयं या हम्म, नगरयात्रा वर्तते, शोभायात्रा वर्तते, रथयात्रा वर्तते, सा अत्यन्तम् अनुकरणीया वर्तते। तेन जनाः प्रेरिताः भवन्ति। हम्म, तत्र साधूनां पुनः प्रत्यक्षदर्शनं तेषां यत् जीवनं वर्तते तद् आदर्शभूतं जीवनं दृष्ट्वापि ते प्रेरिताः भवन्ति। अतः अत्यन्तं सुखदा इयम् अनुभूतिः मया अत्र प्राप्ता तत्र वर्तते। नीलकण्ठधाम्नि आकर्षणस्थानं तु तदेव स्यात्। नगरयात्रा वर्तते, एवं। रात्रौ आरार्तिक्यं वर्तते, हम्म। प्रातः अभिषेकं, तत्सर्वम् एवं च प्रदर्शनी तत्तु स्यादेव, हम्म। परम् एतत् त्रयं तु अतीव आकर्षणम्, अतीव एतत् हा आकर्षणस्थानं। एतत् त्रयम् अस्ति किन्तु प्रदर्शिनी अपि अहं तदपि आकर्षणस्य एकं मुख्यं केन्द्रम् अस्ति। किमर्थम् इत्युक्ते प्रायः तत्र मया एकं सम्पूर्णं दिनं तत्र यापितम्। अनन्तरं अस्माकम् इतिहासग्रन्थेषु रामायणमहाभारतादिषु अस्माकं हम्म, पुराणेषु येषां महापुरुषाणां येषाम् अस्माकं भगवदवताराणां जीवनचरितम् आदर्शभूतं जीवनचरितं तत्र अस्माभिः श्रूयते। तस्य एतस्यां प्रदर्शन्यां प्रात्यक्षिकं क्रियते। ये हम्म, लघु लघु बालाः सन्ति ते बालाः तत्र भगवतः रामस्य भगवतः कृष्णस्य भगवतः स्वामिनारायणस्य
अस्माकं पुराणोक्तानां सर्वेषां महापुरुषाणां यद् जीवनचरित्रं वर्तते तत् सजीवं तत्र ते द्रष्टुं शक्नुवन्ति। तेन बहुविधां ते प्रेरणां प्राप्नुवन्ति। अतः एतद् त्रयं तु मुख्यम् आकर्षणकेन्द्रं वर्तते एव। किन्तु तत्र यत् प्रायः अहम् आकलयामि सहस्राधिकं तत्र विग्रहाः सन्ति समग्रप्रदर्शन्यां मूर्तयः सन्ति। अतः ताः मूर्तयः अपि एतादृशमहापुरुषाणां जीवनचरित्रं प्रदर्शयन्त्यः एतादृश्यः मूर्तयः अपि अस्मान् सर्वान् अपि प्रेरयन्ति। अतः तदपि एकं मुख्यम् आकर्षणकेन्द्रं वर्तते। अतः यथा प्रस्थानत्रयी वर्तते शाङ्करभाष्यादिषु वेदान्तेषु स्वीक्रियते, किन्तु वल्लभादिदर्शनेषु प्रस्थानचतुष्टयं स्वीक्रियते। तद्वदेव एतद् आकर्षणचतुष्टयमपि सर्वजन उपकारकं वर्तते इति मम अत्र अनुभवः वर्तते। एवञ्च अस्मिन् वर्षे सनातनसंस्कृतेः धरोहरसमा वर्तते या संस्कृतपाठशाला एवं सापि आरब्धा। एवं एवं भवद्भिः सापि अवलोकिता इति मन्ये। मया अवलोकिता सापि। तर्हि सापि कथम् अनुभूता भवद्भिः? किं भवति, भारतवर्षस्य प्राणभूताः ये छात्राः सन्ति तेषां यतोहि युवशक्तिः वस्तुतः भारतवर्षस्य आधारभूमिः वर्तते। तादृशानां यूनाम् अत्र ब्रह्मचारीरूपेण एते अस्माकं भारतीयज्ञानपरम्परायां यदा वेदादि शास्त्राणाम् अध्ययनं कुर्वन्ति, गुरुमुखात् कुर्वन्ति, अनन्तरं शास्त्रोक्तानि यानि कर्माणि वर्तन्ते तानि कर्माणि कुर्वन्ति, तर्हि न केवलं तेषां स्वकीयं जीवनम् उज्ज्वलं भवति, अपि तु ते श्रेष्ठाः नागरिकाः भूत्वा श्रेष्ठस्य राष्ट्रस्य निर्माणं कर्तुमपि ते समर्थाः भवन्ति। अत्र पाठशालायां ये बटुकाः सन्ति, ब्रह्मचारिणः सन्ति, तेषां या दिनचरी वर्तते सा दिनचरी अत्र अस्माकं शास्त्रोक्तविधानानुसारिणी वर्तते। तेषां दिनचर्यां कथम् आदर्शं जीवनं छात्राणां भवितुम् अर्हति, ब्रह्मचारिणाम् आदर्शं जीवनं कथं भवितुम् अर्हति, तेन अल्पे काले अल्पे वयसि शास्त्राणाम् अध्ययनं वेदानाम् अध्यापनादिकं सर्वम् अध्ययनादिकं सर्वं समाप्य कथं ते योग्याः नागरिकाः भवेयुः, तेषाम् आधारभूमिसदृशा इयं संस्कृतपाठशाला वर्तते। अपि च केवलम् अत्र एतदपि मया एतस्याः पाठशालायाः एकं वैशिष्ट्यम् अवलोकि स्वामिन्, केवलम् अत्र प्राचीनशास्त्राणामेव अध्ययनाध्यापनं न भवति, अपि तु आधुनिकविज्ञानस्य सङ्गणकतन्त्राणां कम्प्यूटर् इत्यादि विज्ञानस्यापि अत्र अध्ययनं भवति। अतः यथा अस्माकं माननीय प्रधानमन्त्रीमहोदयस्य कश्चन एकः उद्घोषविशेषः वर्तते न, वेद से वेब की ओर। अतः अत्रत्यः छात्राः वेदमपि पठन्ति, तेन सह वेब नाम आधुनिकं यद् विज्ञानं वर्तते, सङ्गणक इत्यादिकं वर्तते, तस्मिन् शास्त्रेपि एते निपुणाः वर्तन्ते। अतः एतस्याः पाठशालायाः एतदेकम् अत्यन्तं वैशिष्ट्यं मया अत्र व्यलोकि। अहं भावयामि एते छात्राः अवश्यं भारतस्य न केवलं योग्याः नागरिकाः भवन्ति, अपि तु अग्रे गत्वा एतादृशश्रेष्ठ सन्तजनानां मार्गदर्शने एते अग्रे गत्वा अत्यन्तं महनीयम् अद्भुतं कार्यं करिष्यन्ति। तादृशछात्राणां निर्मात्री इयं संस्कृतपाठशाला वर्तते इति मया अत्र एषः अलौकिकः आनन्दः एतस्मिन् तीर्थस्थाने अपि अनुभूतः, पाठशाला अपि मया अत्र दृष्टा। अत्यन्तं सुखकरम् इदं वातावरणं वर्तते। अत्र पाठशालायाः एतदेव वैशिष्ट्यम्। अत्र अष्टेभ्यः राज्येभ्यः समागताः छात्राः अस्यां पाठशालायां वर्तन्ते। एवं एवञ्च नीलकण्ठधाम्नः केवलं स्थानविशेषं दृष्ट्वैव अतीव दूरतः, नाम कर्णाटक एवञ्च कल्कत्ता वर्तते, पश्चिमबङ्गाल वर्तते, एवञ्च झारखण्ड वर्तते, छत्तीसगढ़ वर्तते, ततः अपि छात्राः अत्र आगत्य संस्कृतस्य अध्ययनं कुर्वन्ति इत्येव वैशिष्ट्यं वर्तते अस्याः पाठशालायाः। वस्तुतः एष एव एतादृशस्य तीर्थस्थानस्य महिमा वर्तते। सुदूरात् अपि जनाः अत्र आगत्य पठन्ति इत्युक्ते
अत्र तैः किमपि विशिष्टं प्राप्यते। अत एव सुदूरात् जनाः अत्र आगत्य पठन्ति। अभिभावकाः अपि स्वकीयपुत्रान् अत्र प्रेषयन्ति, यतोहि ते जानन्ति अत्र तेषां न केवलम् अत्र अध्यापनं भवति, अध्ययनं सम्यक् भवति, अपि तु तेषां जीवनविकासः भवति, चारित्रविकासः अत्र भवति इति मत्वा ते अत्र प्रेषयन्ति। तच्च अत्र भवति इति मया अत्र प्रत्यक्षं विलोकि। अत एव एतस्याः पाठशालायाः वैशिष्ट्यं वर्तते यत् अष्टेभ्यः अपि राज्येभ्यः अत्र जनाः आगत्य छात्राः पठन्ति। अतः अवश्यम् इयं पाठशाला यद् उद्दिश्य प्रवृत्ता वर्तते तद् उद्देश्यम् अवश्यं पूरयति इति अहं भावयामि। अन्ते भगवच्चरणाम्बुजयोः तदेव प्रार्थयामः। अस्मिन् नीलकण्ठधाम्नि ये जनाः आगमिष्यन्ति तेषां कल्याणं भवेत्, श्रेयोऽपि भवेत्, प्रेयोऽपि भवेत्, तत्सर्वं भगवच्चरणाम्बुजे वयं प्रार्थयामः। अस्तु, नमस्ते, जय स्वामीनारायण, जय हिंद, जय भारत। नमो नमः। जय स्वामीनारायण। जय तु भारतं, जय तु संस्कृतम्। जय जय